ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अधकथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 47 पाठः गतपाठः प्रवृत्तः। अस्मिन् 47 पाठे तत्र सर्वादौ अस्माभिः एध इति धातोः लृङ् लकारस्य ऐधिष्यत ऐधिष्येताम् ऐधिष्यन्त ऐधिष्यथाः ऐधिष्येथाम् ऐधिष्यध्वम् ऐधिष्ये ऐधिष्यावहे ऐधिष्यावहि ऐधिष्यामहि इत्यादीनि रूपाणि साधितानि। तदनन्तरं धातुपाठे के धातवः अनुदात्ताः वर्तन्ते इत्येतस्मिन् विषये तत्र काभिश्चित् कारिकाभिः सङ्कलनं यद् ग्रन्थकारेण कृतं वर्तते ताः कारिकाः अस्माभिः पठ्यमानाः वर्तन्ते। तत्र स्वरान्तेषु तावत् नाम अजन्ताः ये धातवः वर्तन्ते तेषु तावत् ये ऊदन्ताः सन्ति ऋदन्ताः सन्ति यु रु क्षुणु शीं स्नु नु क्षु श्वी डीं षि एते च ये सन्ति एतान् धातून् विना अपि च वृङ् व्रिञ इति एतौ च धातु विना अन्ये ये केऽपि एकाचः अजन्ताः धातवः धातुपाठे पठिताः वर्तन्ते ते सर्वेऽपि धातवः तत्र अनुदात्ताः भवन्ति। किञ्च अस्माभिः अयमपि विशेषः कश्चन ज्ञातः यत् तत्र अनुदात्तेतः धातुः भिन्नः विषयः, अनुदात्तः धातुः भिन्नः विषयः। अनुदात्तः धातुः सः यस्मिन् धातौ सः स्वरः अनुदात्तः भवति स च स्वरः तस्मिन् धातौ तिष्ठति श्रूयते च। अनुदात्तेतधातुः नाम तस्य धातोः सः अनुदात्तसंज्ञकः कश्चन वर्णविशेषः अनुनासिकोऽपि सन् उपदेशे जनुनासिक इत्यनेन सूत्रेण लुप्तः भवति इति। अतः अनुदात्तेतधातुः अनुदात्तः न इति स्मर्तव्यं। सम्यक्। अतः हलन्तेषु एतेषां सङ्कलनं कृतं। ततः तत्र व्यञ्जनान्तेषु के के धातवः अनुदात्ताः वर्तन्ते इति एतदर्थमपि अस्माभिः अग्रिमा कारिका तत्र पठितुम् आरब्धा। तत्र शक्लृ पचमुच ऋच वच विच् सिच् प्रच्छ त्यज निजिर् भजः भञ्ज भुज भ्रश्च मस्जि यज युज रुज रञ्ज विजिर सञ्जि स्वञ्ज सृजः इति एषा कारिका पठिता। अस्याः कारिकायाः पूर्वार्धम् अस्माभिः पठितं नाम पादद्वयं पठितं। तत्र ककारान्तेषु एकः शक्, चकारान्तेषु च पच् मुच् ऋच् वच् विच् सिच् इति षट्, छकारान्तेषु एकः प्रच्छ, धातुः च यः वर्तते सः च धातुः अनुदात्तः भवति। नाम ककारादारभ्य छकारान्तेषु एतावन्तः धातवः अनुदात्ताः भवन्ति। सम्यक्। अपि च अयमपि विषयः अस्माभिः अत्र दृष्टः, विशेषः दृष्टः। प्रथमकारिकायाम् उदात्तानां सङ्कलनं कृतं। तदतिरिक्ताः ये केऽपि धातुपाठेषु अजन्ताः एकाचः दृश्यन्ते ते सर्वेपि अनुदात्ताः। किञ्च हलन्तेषु तु अनुदात्तानां सङ्कलनं क्रियमाणं वर्तते।
अनुदात्तान् एतान् विहाय अन्ये ये अवशिष्टाः सर्वेपि हलन्ताः धातवः धातुपाठे ते सर्वेपि उदात्ताः वर्तन्ते इति तत्र प्रथमकारिकायाम् आसूचकारिकासु कश्चन विषयप्रतिपादनव्यत्यासः अस्माभिः दृष्टः। लक्ष्यं तु एकमेव, अनुदात्तधातूनां परिचयः इति भावः। अस्तु, ततः गतपाठस्य अन्ते अस्माभिः व्याख्यायाः पङ्क्तयः इत्थं पठिताः। तत्र अत्र डुपचष् इत्यस्यैव ग्रहणं प्रसिद्धत्वात्, नाम पचि इत्यत्र, न तु पचि व्यक्तिकरणे इत्यस्य इत्याहुः। मुचुलुमोक्षणे इत्यस्यैव ग्रहणं न तु मुचिकल्पकने इति बहुवादिकस्य। अविशेषात् सर्वस्य इत्यन्ये छान्तेषु प्रच्छ एकः, प्रच्छ इत्यकार उच्चारणार्थः। अणिजिरित्यत्र इर इतसंज्ञा वक्ष्यते। भञ्ज भुज इत्यादि सृज इत्यन्तम् एकं पदम् इति एतावत् पर्यन्तम् अस्माभिः गतपाठे पठितं। यद्यपि भञ्ज इत्यतः आरभ्य सृज एतावत् पर्यन्तः यः उत्तरार्धः भागः अस्याः कारिकायाः वर्तते, सोऽयम् उत्तरार्धः भागस्तु अधुना अस्माभिः पठनीयः वर्तते। सम्यक् एतावान् विशेषः अस्माभिः गते पाठे पठितः। अयञ्च भुवादिप्रकरणस्य 47 पाठः आसीत्। अधुना भुवादिप्रकरणस्यास्य अस्माकं क्रमे तत्र 48 पाठः अग्रे आरब्धो भवति। समीचीनम्। तत्र कथयति जान्तेषु, नाम जकारान्तेषु त्यज निज भज भञ्ज भुज भ्रश्च मश्च यज रुज रज रञ्ज विज स्वञ्ज सञ्ज सृज इति 15। नाम द्वितीयायाः कारिकायाः उत्तरार्धे एते 15 धातवः जकारान्ताः पठिताः वर्तन्ते। एते अनुदात्ताः भवन्ति। सम्यक्। अग्रे अद्क्षुरित्यादि अद्क्षुद् इत्यादि तृतीया कारिका अग्रे आरब्धा भवति। कथयति अद्क्षुद् इत्यादि नुद् इत्यन्तम् एकं पदं। नाम तृतीया कारिकायाः अथवा तृतीयस्य श्लोकस्य आरम्भे अद् इत्यतः आरभ्य नुदः एतावत् पर्यन्तम् एकं पदं भवति। कथमस्ति? अद्क्षुद् खिद् छिद् तुद् नुदः इति कथयति। तत्र तुद् इत्यकारः उच्चारणार्थः इति। अद्क्षुद् खिद् छिद् तुद इत्यत्र दकारात् परतः अकारः अस्ति खलु, सः उच्चारणार्थः वर्तते। सम्यक्। अपि च गतपाठे अस्माकं शक्लु पचमुचरिच इत्यादिषु तत्र छन्दोभङ्गापत्तिः एकत्र क्वचित् जायमाना आसीत् किल। नाम तत्र प्रायः द्वितीयपादे छन्दोभङ्गापत्तिः अस्माभिः दृष्टा। पुनः पश्यामः एकवारं। शक्ल् पच् मुच् रिच् वच् विच् सिच् एतावत् पर्यन्तम् 8 स्वराक्षराणि भवन्ति खलु। अग्रे प्रच्छ सिचं यावत् परिगणनं कृतं खलु। प्रच्छ त्यज् निजिर् भजः। अत्र अस्माभिः क्वचित् एकत्र अकारः उच्चारणार्थः स्वीकर्तव्यः। त्यज इत्यत्र वा अकारः उच्चारणार्थः स्वीकर्तुं शक्यः वा न वा? त्यज जकारात् परतः अत्राकारः उच्चारणार्थः ग्राह्यः, अन्यथा छन्दोभङ्गः इति मया मम पुस्तके अङ्कन्या लिखितम्। अन्यथा छन्दोभङ्गः, एवं खलु।
तर्हि एवं रीत्या तत्र समन्वयनं कर्तुं शक्यते, तर्हि क्लेशः नास्ति। नाम द्वितीयपादे अपि 8 अक्षराणि स्वीकर्तुं शक्यन्ते। क्वचित् पुस्तकेषु तथा स्यादपि, परन्तु मम सविधे पुस्तकं यद् विद्यमानं वर्तते तत्र तु मम परिगणनानुसारेण 7 एव स्वराक्षराणि लभ्यमानानि वर्तन्ते इति कृत्वा। अस्तु, प्रकृतमनुसरामः। कथयति तुद इत्यकारः उच्चारणार्थः। नाम तृतीयायाः कारिकायाः प्रथमे पादे तुद इत्यत्र यः अकारः वर्तते सः उच्चारणार्थकः केवलः। एवं किल। अग्रे कथयति पद्यभिदित्येकं पदं। पद्यभित् इति पृथक्तया एकं पदं वर्तते। अपि च दकारान्तानां सङ्कलनं प्रचलति इत्यपि स्मर्तव्यं। सम्यक्। तर्हि पद्यभिद् इति एकं पदं समाहारद्वन्द्वः, नाम तत्र समाहारद्वन्द्वः वर्तते, अतः नपुंसकलिङ्गम् एकवचनं च अवगन्तव्यं। कथयति पद्येति श्यनानिर्देशः। श्यन् प्रत्यय शन् विकरणेन अत्र निर्देशः कृतः वर्तते। वस्तुतः पद इत्येव धातुः। विद्यति अग्रे अस्ति खलु, विद्यतिर्विनद् इति। विद्यतिरिति श्यनानिर्देशः। विद्यतिः इति पृथक् पदम् अस्ति। विद्यतिः इति श्यनानिर्देशः, स्तिपा च शना स्तिपा च निर्देशः। विद् इति धातुः दैवादिकः ग्राह्यः। एवं खलु। अग्रे कथयति विनदिति श्नमा-निर्देशः। विनद् इति श्नमा-निर्देशो वर्तते। सम्यक् इत्यस्ति। तर्हि प्रकृते दकारान्ताः एव सर्वेपि धातवः श्लोकस्य पूर्वार्धे परिगणिताः वर्तन्ते। तान् युगपत् अग्रे क्रमशः पठिष्यति, व्याख्याता पठिष्यति। अधुना श्लोकं विभज्य बोधयन् अस्ति। सम्यक्। अग्रे कथयति सदि स्कन्दी हदि क्षुधिः इति इका निर्देशः। एवं खलु। स्विद्यति बुध्यति इति स्तिपा श्यन् विकरणयोर्निर्देशः इति। नाम अग्रिमपादद्वयं पठामः चेत् शदसदि स्विद्यति स्कन्दी हदि क्रुधक्षुधि बुध्यति इत्यत्र शदि स्कन्दी हदि क्षुधि एषु धातुषु सदि पश्यन्तु द्वितीयधातुत्वेन पठितः तृतीयपादे। हदि अग्रे गच्छन्तु। स्कन्दी एतदनन्तरं हदि अस्ति मूलश्लोके पश्यन्तु। क्षुधि क्रुध एतदनन्तरं वर्तते क्षुधि। अनयोः धातोः नाम एतेषां धातूनाम् इका निर्देशः कृतः वर्तते ग्रन्थकारेण। कथयति स्विद्यति बुध्यति। स्विद्यति तृतीयः धातुः अस्मिन् श्लोकार्थे, श्लोकस्य उत्तरार्धे अर्थात् तृतीये पादे। तदनन्तरं बुध्यति सर्वान्ते अस्ति बुध्यति इति। अत्र वस्तुतः शदसदि स्विद्यति स्कन्दी हृदि क्रुध एतावत्पर्यन्तम् एकं पदं ग्राह्यं। क्षुधि बुध्यति, क्षुधिश्च बुध्यतिश्च क्षुधि बुध्यति अनयोः द्वयोः इतरेतरयोगद्वन्द्वात् पृथक् पदं ग्राह्यं। सम्यक्। परन्तु हदि एतावत्पर्यन्तमेव अस्माभिः आदौ चिन्तनं कर्तव्यं। यतोहि हदि एतावत्पर्यन्तं दकारान्ताः धातवः सङ्कलिताः जाताः। क्रुध इत्यतः तु धकारान्ताः धातवः आरब्धाः। अतः दकारान्तेषु नाम अदक्षुदुखिद इत्यतः आरभ्य हदि एतावत्पर्यन्ताः दकारान्ताः ये सन्ति ते भवन्ति एवं। कथयति अग्रे व्याख्याता। किं पश्यन्तु। ततश्च दान्तेषु अद् क्षुद् खिद् छिद् तुद् नुद् पद् श्यन्विकरणः। नाम पद् श्यन्विकरणः केवलः, न तु अन्ये। भिद् विद् विदपि षण्विकरणः। पुनः विद् खलु, विनद् इति उक्तं खलु, विद् श्नं विकरणः नाम रुदहादिगणस्थः सः धातुः। शद् सद् स्विद् नाम षण्विकरणः।
यतः विकरणप्रत्ययेन तत्र निर्देशः जायते। षण्विकरणः नाम दैवादिकः धातुः। कथयति स्कन्दः इति 15। तर्हि दकारान्तेषु अपि 15 धातवः सन्ति हलन्तेषु ये तावता अनुदात्ताः वर्तन्ते इति भावः। सम्यक्। अधुना दकारान्ताः तु परिगणिताः। अधुना धकारान्तानां विषये अग्रे उच्यते। बन्धिरिति मूले पश्यन्तु श्लोकं। बन्धि आम्, परन्तु धकारान्तेषु धातुद्वयं पूर्वमपि पठितं वर्तते। किं पूर्वस्मिन् श्लोके धातुद्वयं न धातुत्रयं क्रुध क्षुधि बुध्यति इति तदपि स्मर्तव्यं। क्रुध क्षुध बुध सम्यक्। तेषामपि युगपदग्रे परिगणनं करिष्यति, परन्तु अधुना चतुर्थी या कारिका वर्तते, एवं खलु, तां कारिकाम् अधुना व्याख्यातुम् आरब्धवान् व्याख्याता। चतुर्थी कारिका भवति, तत्र कथयति व्याख्याता। क्षणमेकं 9, 10, 11 श्लोकाः एते आहत्य सन्ति। भवतु नाम प्रकृतमनुसरामः। बन्धिरिति नाम एकवारं वयं श्लोकं पठामः मूले। बन्धिर्युधिरुधिः राधिव्यधशुधः साधिसिद्ध्यति मन्यहन्नाप् क्षिपच्छुपि तपतिपस्त्रिप्यति दृप्यति इत्येवं रीत्या चतुर्थी एषा कारिका अत्र आरब्धा भवति। कथ्यते बन्धिरिति इकानिर्देशः। व्याख्याता श्लोकं विभज्य बोधयति। बन्धिः इति पृथगेव पदं वर्तते। बन्धिः युधिः युधिरुधिः इति अपरं पदं भवति। तदेव कथयन् अस्ति। युधिरुधिः इत्येकं पदं नाम इतरेतरयोगद्वन्द्वः च अत्र वर्तते। युधिश्च रुधिश्च युधिरुधिः। सम्यक्। इकानिर्देशः नाम उभयत्रापि इकानिर्देशः अत्र वर्तते। अतः तत्र यथा मतिश्च हरिश्च मतिहरी इति कथयेम, तद्वत् अत्रापि अस्तु। कथयति इकानिर्देशः। अस्तु, इकानिर्देशः कृतः नाम युधरुध एतद्धातुद्वयम् एतेन विवक्षितमिति। अग्रे कथयति राधिव्यधशुधः इति एकं पदं मूले। राधिव्यधशुधः एवं खलु। कथयति राधि इति इकानिर्देशः। सम्यक्। राधिश्च व्यधश्च शुधश्च इतरेतरयोगद्वन्द्वः अत्र भवति। राधि व्यधशुध इति शब्दस्य बहुवचनम् इदं भवति। अग्रे कथयति साधिसिद्ध्यति इति द्वन्द्वः नाम इदमपि पृथक् एकं पदं भवति। साधिसिद्ध्यति नाम साधिश्च सिद्ध्यतिश्च। साधिसिद्ध्यति नाम साधधातुः सिद्धधातुश्च। कथयति साधि इति इकानिर्देशः इति। सिद्धधातोः तु तत्र ष्टिपा श्यना च निर्देशः कृतः वर्तते इति भावः। अस्तु। कथयति अग्रे नाम आहत्य चतुर्थ्याम् अस्यां कारिकायां नैव सद्यः प्राक्तनकारिका या वर्तते तस्याः तस्याम् अन्ते परिगणितं धातुत्रयं। चतुर्थी च एषा या कारिका वर्तते अस्याः पूर्वार्धं सङ्कलय्य कथयति। नाम एतावति भागे नाम गतकारिकायाः गतश्लोकस्य अन्तिमधातुत्रयम् अस्य श्लोकस्य च पूर्वार्धं यद् वर्तते तत्र धकारान्ताः धातवः पठिताः वर्तन्ते। ते च एवं सर्वेषां सङ्कलनं विधाय व्याख्याता अग्रे पठति। ततश्च धान्तेषु क्रुध क्षुध बुध तत्र ष्यन्विकरणः नाम दिवादिप्रकरणस्थः। बन्ध युध रुध राध व्यध शुध साध सिध नाम
श्यन् विकरणः नाम दिवादिप्रकरणस्थः एव न सः धातुः अन्यत्रापि पठ्यते अन्यस्मिन् गणेपि सः न अत्र ग्राह्यः अत्र तु अयमेव ग्राह्यः इति भावः सम्यक् नाम षण्विकरणः एव विवक्षितः अस्ति अत्र इति भावः इति 11 तर्हि धकारान्तेषु कति धातवः सन्ति 11 सन्ति येषां च अन्तर्भावः तत्र कस्मिन् भवति अनुदात्तधातुषु भवति अनुदात्तेषु धातुषु भवति इति भावः सम्यक् इदानीं धकारान्तेभ्यः अनन्तरं तथ दध न नकारान्तानां धातूनां विषये सङ्कलनं क्रियते कथयति मन्येत्यादि मूले पश्यन्तु मन्यहन्नाप् मन्यहन् प्रायः धातुद्वयमेव नकारान्तेषु अनुदात्तत्वेन अस्ति कथयति मन्येत्यादि तिपः इत्यन्तम् एकं पदं मूले पश्यन्तु तिपः आं पश्यन्तु मूले मन्यहन्नाप् क्षिपक्षुपि तप् तिपः एवमस्ति खलु तर्हि मन्य इत्यतः आरभ्य तिपः एतावत्पर्यन्तम् एकं पदं भवति तत्र कथयति मन्येति श्यनानिर्देशः नाम दिवादिगणस्थः मन् इति धातुः अत्र ग्राह्यः इति भावः सम्यक् श्यनानिर्देशः भवति तत्र नाम प्रकृते कथयिष्यति अग्रे नाम नकारान्तेषु धातुद्वयमेव मन् इति हन् इति च अनुदात्तं भवति तद् अग्रे योगदेव सङ्कलनं करिष्यति अग्रे कथयति छुपि इति इकानिर्देशः छुपि इति अस्ति छुप् इति धातुः कश्चन तस्य इकानिर्देशः कृतः वर्तते कथयति तृप्यति इति द्वन्द्वः शनानिर्देशः तत्रैव पश्यन्तु तृप्यति अर्थात् तृप्यति अत्र उभयत्रापि शनानिर्देशः कृतः वर्तते सम्यक् कथयति लिबित्यादि यम इत्यन्तम् एकं पदं मूले नाम पञ्चम्याः कारिकायाः तत्र प्रथमं पादं पश्यामः अथवा आरम्भात् पाठं कुर्मः लिपुलुप् वपशप् स्वपसृपि यभरभलभ गं नं यमः यमो इति जातमस्ति सन्धिवशात् यमः इति एतावत्पर्यन्तम् एकं पदं रमिः इति पृथक्तया पदं सृपीति इकानिर्देशः अत्रैव मध्ये सृपि इति पठितं खलु तत्र तस्य इकानिर्देशः कृतः वर्तते धातोः इकृष्टिपौ धातुनिर्देशे इति अस्माभिः पूर्वं श्रुतमेव वर्तते असकृत् सम्यक् अग्रे रमिरिति भिन्नं पदं रमिः इति भिन्नं पदं तद्दृश्यते एव इकानिर्देशः तथा च नाम तथा च इत्यतः आरभ्य मन्यहन् इत्यतः आरभ्य रमिः एतावत्पर्यन्तं नकारान्ताः पकारान्ताः मकारान्ताः च ये धातवः पठिताः सन्ति ते के कति च तान् पुनः सरलतया कथयति व्याख्याता तथा च नान्तेषु मन्हन् इति द्वौ एवं खलु मनिः ष्यन्विकरणः एवं खलु मन्येति षन् नाम ष्य दिवादिगणीयः इति भावः कथयति पान्तेषु नाम पकारान्तेषु आप् क्षिप् छुप् तप् तिप् तृप् दृप् लिप् लुप् वप् शप् स्वप् सृप् इति 13 नाम पकारान्ताः कति सन्ति 13 सन्ति ये च अनुदात्ताः वर्तन्ते सम्यक् अग्रे कथयति भान्तेषु नाम कारिकायाः पूर्वार्धे तत्रैव यभरभः इति उक्तं खलु अतः भान्तेषु नाम भकारान्तेषु कथयति यभरभलभ इति त्रयः वर्तन्ते मान्तेषु
गमनं यम्रम् इति चत्वारः मूले पठिताः खलु श्लोके तत्रैव गमनं यमोरमिः इति पठितं खलु। अतः एते चत्वारः मकारान्तेषु अनुदात्ताः वर्तन्ते इति भावः। सम्यक् अग्रे कथयति। कृषिरित्यादि स्पृश इत्यन्तम् एकं पदम् इति। नाम पञ्चम्याः कारिकायाः अथवा पञ्चमस्य श्लोकस्य तत्र विषये कथयति। नाम कृषि इत्यतः आरभ्य स्पृशः एतावत् पर्यन्तम् एकं पदं पठामः। मूले कृषिर्दंशि दिशि दृश मृष ऋष ऋष लिश विष स्पृशः इति एकं पदं भवति। कृषिः इति पृथक् पदं भवति। कथयति। दृशिरिति च दृशिर् इति च इत्। तत्र मूले पश्यन्तु, दृशिर् इति च इरित्। दृशिर् क्वापि पठितो वा? कृषि दंशि दिशि दृश मृष ऋष ऋष लिश विष दृश् दृश् इत्येव अस्ति। नाम दृशिति दृश् इति यद् मूले नाम अस्यां कारिकायां पठितं सः इरित् वर्तते। नाम दृशिर् इति सः धातुः वर्तते। तस्य इरः इति संज्ञावाच्या इति अग्रे वक्ष्यते मूले एव। अस्तु। कृषिदिशि दंशि इति इकानिर्देशः। नाम एतेषाम् इकानिर्देशः कृतः वर्तते इति भावः। कथयति। तथा च शान्तेषु नाम अस्मिन् पदे शकारान्ताः नाम तालव्यशकारान्ताः धातवः पठिताः वर्तन्ते। कथयति। कृष दंश दृश दिश मृष ऋष ऋष लिश विष स्पृश इत्येते दश नाम एते आहत्य दश वर्तन्ते इति भावः। सम्यक् अग्रे कथयति। कृषिरिति पृथक् पदं नाम कृषि इति तु पृथक्तया एकं पदं भवति। कृष इति तत्र शकारः यः वर्तते सः तत्र दृश्यते इति भावः। इकानिर्देशः तस्य इकानिर्देशः कृतः वर्तते। नाम शकारान्तेषु अयमपि एकः अनुदात्तः धातुः भवति। अनुदात्तेतः इति न, परन्तु अनुदात्ताः एव एते सर्वेपि अस्माभिः पठ्यमानाः वर्तन्ते। सम्यक् अग्रे कथयति। त्विषित्यादि श्लिष्यतयः इत्यन्तमेकं पदं पश्यन्तु। तत्र षष्ठस्य श्लोकस्य आरम्भात् पश्यन्तु। तत्र त्विषतुष द्विषदुष पुष्य पिष विषशिष शुषश्लिष्यतयः श्लिष्यतयो इति सन्धिवशात् तयो इति श्रूयते। श्लिष्यतयः इति वस्तुतः वर्तते। सम्यक् इत्यन्तम् एकं पदं नाम एतावत् पर्यन्तम् एकं पदम् अत्र भवति। तत्र पुष्य इति पठितं खलु मध्ये धातुः पठितः खलु। तत्र विशेषं कथयति व्याख्यातः। पुष्येति शनानिर्देशः नाम दिवादिभ्यः शन् नाम दैवादिकः धातुः पुष अत्र ग्राह्यः न तु अन्यस्मिन् गणे विद्यमानः इति भावः। श्लिष्यति इति शन् विकरणस्य स्तिपानिर्देशः। श्लिष्यति इत्यत्र श्यन् विकरणः पठितः। अयमपि धातुः दैवादिकः एव अर्थात् दिवादिभ्यः शन् इति अग्रे पठिष्यते। दिवादिगणस्थ एव अयमपि धातुः इति भावः। कथयति। शन् विकरणस्य नाम स्तिपानिर्देशः कृतः वर्तते। तत्तु दृश्यते एव। तथा च शान्तेषु नाम आहत्य शकारान्ताः कुतः आरभ्य पञ्चमस्य श्लोकस्य अन्ते कृष इति धातुः यः पठितः ततः आरभ्य तथा च शान्तेषु कृष तुष तुष द्विष दुष पुष अर्थात् शन् विकरणः इत्युक्तमेव। पिष विष शिष शुष श्लिष श्लिष अपि शन् विकरणः इति एकादश नाम शकारान्तेषु एते एकादश धातवः वर्तन्ते। ये एकादश धातवः तत्र अनुदात्ताः सन्ति। सम्यक् अनुदात्तस्य च फलं किम्? अनुदात्तङ्गित क्षन्तव्यः एतद् उपदेशे क्षन्तव्यः किमासीत्? एका च उपदेशे अनुदात्ता। अत्र एतेषां परतः विहितस्य वलादेः आर्धधातुकस्य इडागमः न भवति। तदपि स्मर्तव्यं। तदर्थं वयम् अत्र अनुदात्तान् धातून् सङ्कलयन्तः स्मः। सम्यक् अग्रे कथयति। घसिरिति पृथक् पदं। सम्यक् नाम घसिः
आम् षष्ठस्य श्लोकस्य तत्र पूर्वार्धे अन्ते घसिः नाम सकारान्तः धातवः अधुना सङ्कल्यमानः वर्तन्ते इति भावः। सम्यक् कथयति। इकानिर्देशः नाम अस्य इकानिर्देशः कृतः वर्तते। अग्रे कथयति वसतिः इति पृथक् पदं स्तिपानिर्देशः। वसतिः मूले नाम षष्ठस्य श्लोकस्य उत्तरार्धस्य आरम्भे वसतिः इति अस्ति खलु, तत्र तदिदमपि पृथक् पदं भवति इति तत्र स्तिपानिर्देशः कृतः वर्तते इति भावः। कथयति सान्तेषु घस् वस् इति द्वौ इति नाम तत्र सकारान्तेषु द्वौ एव धातु घस् अपि च वसति इत्यत्र पठितः यः वस् इति। इदानीं हकारान्तानां विषये उच्यते। कथयति दः दिहि दुः इति द्वन्द्वः मूले पश्यन्तु दः दिहि दुहः इति इतरेतरयोगद्वन्द्वः अत्र भवति। कथयति दिहीति इका निर्देशः विर्देशः इति जातम् अस्ति मम पुस्तके, तत्र निर्देशः इति क्रियताम्। विर्देशः इति न निर्देशः इति। सम्यक् अस्तु। दहि तस्य इकानिर्देशः कृतः वर्तते। दहि इति न दिहि इत्यस्य। अस्तु। अग्रे कथयति नः मिह रुह लिह इति समाहारद्वन्द्वः मूले नः मिह रुह लिह इति। अत्र समाहारद्वन्द्वः वर्तते एतेषां चतुर्णां धातूनाम्। अग्रे कथयति वहिरिति पृथक् पदम् इकानिर्देशः नाम तत्र वहि इति यत् पठितं वर्तते तत् पृथक्तया पदं वर्तते, तस्य इकानिर्देशः कृतः वर्तते। तथेति चकारपर्यायः नाम वहिः वहिश्च इति तथा इति चार्थे अत्र प्रयुक्तं वर्तते अव्ययम् इति भावः। कथयति हान्तेषु नाम हकारान्तेषु दह दिह दुह नः मिह रुह लिह वह इत्यष्टौ इति। नाम हकारान्तेषु प्रकृते एतावन्तः धातवः अत्र पठिताः वर्तन्ते। कति अष्ट वर्तन्ते। एते दहादयः हकारान्तेषु अष्टौ धातवः अनुदात्ताः भवन्ति इति भावः। सम्यक् कथयति अनुदात्ताः हलन्तः धातवः अत्र अस्ति सर्वेषामपि धातूनाम् अन्वयः 2,100 इति। 2,100 नाम 1,100 एते धातवः एतावता अस्माभिः षड्भिः श्लोकैः परिगणिताः इति भावः। कति श्लोकाः 2,100 श्लोकाः 102 आङ्ग्लभाषया उच्यते इति। तर्हि हलन्तेषु एते 2,100 धातवः तादृशाः वर्तन्ते ये अनुदात्ताः सन्ति। यतोहि हलन्ताः धातवः अधिकाः वर्तन्ते। सम्यक् हलन्ताः इमे अधिकाः वर्तन्ते, अतः अधिकेषु अपि अधिकानां परिगणनापेक्षया न्यूनानामेव सङ्कलनं वरम् इति कृत्वा 2,100 धातवः अत्र परिगणिताः। अजन्तेष्वपि वर्तन्ते, परन्तु तत्र उदात्ताः ये सन्ति ते न्यूनाः वर्तन्ते, अन्ये सर्वेपि अनुदात्ताः वर्तन्ते। अतः उदात्तानामेव सङ्कलनं कृतं, तद्विहाय अन्ये ये सन्ति ते अनुदात्ताः इति प्रथमायां कारिकायाम् उक्तम्। सम्यक् अत्र अनुदात्ताः न्यूनाः वर्तन्ते, उदात्ताः अधिकाः वर्तन्ते हलन्तेषु। अतः अनुदात्तानां सङ्कलनं कृतम्, उदात्तास्तु स्वतः एव गृहीताः भविष्यन्ति यदि अनुदात्ताः अस्माकं बुद्धौ वर्तन्ते इति। सम्यक् किमपि नास्ति, 15 दिनानि यावदपि वयं यदि प्रातः मध्याह्ने रात्रौ च 3 पारायणम् एतासां कारिकाणां कुर्मः तर्हि सहजतया सरलतया एव इमाः कारिकाः कण्ठस्थी भवन्ति। अस्तु। अग्रे तर्हि अनुदात्ताः हलन्तेषु धातवः 2,100 इति 7 श्लोकस्य पूर्वार्धे इदम् उक्तम्। अग्रे कथयति व्याख्याता भाष्ये मृषेः शान्तेषु पाठस्तु लेखकप्रमादकृतः इति भावः इति।
शान्तेषु मृषधातुः तत्र भाष्ये पठितः। षकारान्तेषु मृषधातुः अत्र न पठितः खलु। पश्यन्तु, कृषि द्विष तुष द्विष दुष पुष्य विष विष पिष विष शीष शुष श्लिषतयः। अत्र मृष इति नास्ति। तर्हि भाष्ये मृष इति धातुः अपि सङ्कलने दृश्यते। भाष्ये अपि इदं सङ्कलनं कृतं वर्तते। भाष्ये मृषेः शान्तेषु पाठसु, नाम मृषधातुः यः वर्तते तस्य षकारान्तेषु पाठः तु लेखकप्रमादकृतः इति भावः। सः तु केनचन लेखकेन प्रमादेन तत्र प्रवेशितः वर्तते सः धातुः। कः? मृषधातुः। सः अनुदात्तः न इति भावः। कथयति, अथ पान्तेषु द्वयोः श्यनानिर्देशस्य फलमाह इति। एवं खलु। पकारान्ताः धातवः पठितः खलु अस्माभिः। तत्र द्वयोः धात्वोः तत्र श्यनानिर्देशः कृतः खलु। कयोः? तृप्यति द्रुप्यति, तृप्यति द्रुप्यति नाम तृप् अपि च द्रप्, तृप् अपि च द्रिप्। कथयति, फलमाह किमाह? तुदादाविति नाम श्यना कुतः? तयोः पाठः कृतः। चतुर्थी कारिका या वर्तते तस्याः उत्तरार्धे एतद्धातुद्वयम् अस्माभिः अधुनैव पठितं। तयोः च द्वयोः धात्वोः श्यनानिर्देशः कृतः वर्तते। सः कुतः? नाम श्यनानिर्देशस्य फलं किं, प्रयोजनं किम् इत्यस्ति उच्यमानं। सम्यक्। तुदादाविति उच्यते। नाम तत्र मूले पश्यन्तु, तुदादौ मतभेदेन स्थितौ यौ चुरादिषु। अग्रे तत्रैव त्रिपद्रुपीतौ वारयितुं श्यनानिर्देश आदृतः इति। तुदादौ मतभेदेन स्थितौ यौ च चुरादिषु इति। एवं खलु। व्याख्याता अन्वयमुखेन श्लोकस्य अर्थं कथयति। नाम यौ त्रिपद्रुपी नाम तृप् अपि च द्रुप् इति एतद्धातुद्वयं तुदादौ चुरादौ च, नाम तुदादिगणे अपि वर्तते चुरादिगणे अपि वर्तते। तुदादौ च मतान्तरीयत्वेन धातुपाठे स्थितौ। नाम एवं मतान्तरं पुरस्कृत्य धातुपाठे एतद्धातुद्वयं नाम केचन तत्र तुदादौ अपि अनयोः ग्रहणं कुर्वन्ति, चुरादौ अपि ग्रहणं कुर्वन्ति। गणद्वये समानमेव धातुद्वयं पठन्ति। तृप् अपि च द्रुप् इति। कथयति, मतान्तरीयत्वेन धातुपाठे स्थितौ तौ अनुदात्तेभ्यः वारयितुम्, अनुदात्तेभ्यः तयोः वारणं कर्तुं श्यनानिर्देशः अभ्युपगतः इत्यर्थः इति। नाम तुदादौ यदि एतौ पठितौ तदा तु अनयोः अनुदात्तत्वं न भवति, परन्तु तत्र चुरादौ तुदादौ चुरादौ च मत आमामां परन्तु क्षन्तव्यः, पूर्वं किमुक्तं? तुदादौ मतभेदेन स्थितौ यौ चुरादिषु। एवं नाम एतद्धातुद्वयं तुदादिगणे अपि पठितौ चुरादिगणे अपि पठितौ स्तः, परन्तु वस्तुतः दिवादिगणे अनयोः पाठः वर्तते, दिवादिगणे अपि अनयोः पाठः वर्तते। अतः तुदादिगणे यौ तृप् द्रुप् इति एतौ धातौ पठितौ, चुरादिगणे च यौ तृप् द्रुप् एतौ धातौ च यौ पठितौ, तयोः अनुदात्तत्वं न भवति। परन्तु दिवादिगणे पठितयोः एव द्वयोः तृप् द्रुप् इत्यनयोः दिवादिगणे एवं खलु, दिवादिगणे एव पठितयोः अनयोः द्वयोः धात्वोः तत्र अनुदात्तत्वं भवति इति भावः। तदेव कथयन्नस्ति, तौ अनुदात्तेभ्यः वारयितुं श्यनानिर्देशः अभ्युपगतः इत्यर्थः। नाम श्यनानिर्देशः अत्र कृतः, विहितः। तुदादिगणे पठितौ चुरादिगणे च पठितौ यौ द्वौ धातौ तयोः, नाम तृपद्रुपी इत्येतौ यौ धातौ यौ स्तः, तयोः अनुदात्तत्वं कुतो न इति चेत् तत्र एका च उपदेशेन दात्तात् इति निषेधः न प्रवर्तेत। तदर्थं
दिवादिगणे पठितयोः एव अनुदात्तत्वं कुतः इति चेत् तत्र एकाच उपदेशेन उदात्तात् इति निषेधः प्रवर्तेत तदर्थम् इति भावः। सम्यक् कथयति। अतः एव शेमुचादिनामिति सूत्रभाष्ये त्रिपितः द्रिपितः इत्युदाहृतं सङ्गच्छते इति भावः। पश्यन्तु, त्रिपितः द्रिपितः इत्यत्र त्रिपधातोः क्तप्रत्ययः, द्रुपधातोः क्तप्रत्ययः, इडागमः कृतः वर्तते वा न वा? तर्हि अत्र अनुदात्तत्वं न ग्राह्यं त्रिपद्रुप इत्यनयोः धातोः, अन्यथा एकाच उपदेशेन उदात्तात् इत्यनेन क्तप्रत्ययस्य इडागमः न स्यात्। परन्तु भाष्ये कृतेन व्यवहारेण ज्ञायते यत् अनयोः इडागमः अपि भवति। इडागमः भवति यदि तर्हि अत्र नाम णिज्विकरणः तत्र चुरादिगणे पठितः यद्धातुद्वयम् एतद् वर्तते, अपि च तुदादिगणे च पठितं यद्धातुद्वयं वर्तते, तयोः अनुदात्तत्वेन सङ्कलनं न भवतु। षण्विकरणयोः नाम दिवादिगणे पठितयोः एव अनुदात्तत्वेन सङ्कलनं भवतु इति भावः। इति तुदादौ मतभेदेन स्थितौ यौ च चुरादिषु क्षन्तव्यः त्रिपि तौ वारयितुं शनानिर्देश आदृतः इति। त्रिपि नाम तौ वारयितुं यौ तुदादिगणे पठितौ यौ च चुरादिगणे पठितौ तयोः निवारणं भवतु, नाम अनुदात्तत्वकोटौ तौ न प्रविशेताम्। अपि तु दिवादिगणे पठितयोः एव अनुदात्तकोटौ प्रवेशः स्यात्, तदर्थं श्यना निर्देशः कृतः इति भावः। षण्विकरणेन निर्देशः कृतः चतुर्थ्यां कारिकायाम् इति भावः। सम्यक्। किञ्चेति अग्रे कथयति। किञ्च कथयति अन्यदपि वक्ष्यते इत्यर्थः, नाम अन्यदपि किञ्चिदत्र कथयामः। स्विद्यपद्यौ सिद्ध्यबुद्ध्यौ मन्य पुष्यश्लिषश्यना वसिष्यपालुका यौतिर्निर्दिष्टो अन्यनिवृत्तये इति। स्विद्य पश्यन्तु शनानिर्देशः अस्ति स्विदधातोः, पद्य शनानिर्देशः कृतः, सिद्ध्य शनानिर्देशः कृतः, बुद्ध्य शना बुध्यति इत्यत्र शनानिर्देशः खलु कृतः, मन्य शनानिर्देशः कृतः, पुष्य पुषधातोः शनानिर्देशः कृतः, श्लिषश्यना श्लिष्यति श्लिष इति धातोः अपि तत्र शनानिर्देशः कृतः। एवं खलु कथयति। वसिः शपा नाम वसधातोः शपानिर्देशः कृतः सकारान्तेषु वा न वा? घसिः वसति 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 अत्र पश्यन्तु शपानिर्देशः कृतः। ततश्च श्लोके पुनः पश्यन्तु लुका यौतिः नाम यौति यु धातोः लुका निर्देशः कृतः यु। तत्र यौति प्रथमायामेव कारिकायां यौति यु तत्र लुका निर्देशः कृतः। अधिप्रवृद्धिभ्यः शपः अदादिगणे लुक् भवति। निर्दिष्टः अन्यनिवृत्तये नाम अयं धातुः सर्वोऽपि अन्यस्य धातोः निवृत्तये, नाम अन्यः एतादृशः धातुः गणान्तरे पठितः वर्तते यदि तस्य निवृत्तिः भवतु, तदर्थम् एवं रीत्या निर्देशः कृतः। स्विद्य दैवादिकः धातुः एव स्विद् स्वीकर्तव्यः, कुतः शनानिर्देशः कृतः अस्ति अतः। पद्य दैवादिकः एव ग्राह्यः, एवं सिद्ध बुद्ध मन पुष श्लिष एते दैवादिकाः एव ग्राह्याः, तेषाम् एव प्रकृते अनुदात्तत्वं भवति। अन्यत्र पठिताः यदि एते धातवः वर्तन्ते तदा अनुदात्तत्वं न भवति एतेषाम् इति भावः। वसिः शपा नाम भुहादिगणे पठितः एव वस् धातुः अनुदात्तः। लुका यौति अदादिगणे नाम लुग्विकरणः प्रत्ययः अदादिगणः नाम लुका यौति नाम यु धातुः आदादिकः एव ग्राह्यः, अन्यत्र पठितः चेत् सः न स्वीकर्तव्यः। अतः अन्यस्य निवृत्तिः भवतु, तदर्थं प्रकृते श्यना शपा लुका वा धातूनां निर्देशाः आसु कारिकासु कृताः वर्तन्ते इति भावः। सम्यक्।
अस्य व्याख्यानं कुर्वन् कथयति व्याख्याता अग्रे विकरणान्तरनिवृत्तये इत्यर्थः। नाम विकरणान्तरस्य नाम अन्यस्य गणस्य अन्यस्मिन् गणे पठितस्य धातोः ग्रहणम् अत्र न भवतु, तदर्थम् एतेषां धातूनाम् अत्र प्रत्ययविशेषं पुरस्कृत्य, नाम प्रत्ययविशेषः नाम तदेव शन् शप् लुक् इत्यादिः, तं प्रत्ययविशेषं पुरस्कृत्य धातोः अत्र नाम एतेषां धातूनाम् अत्र निर्देशः कृतः इति भावः। तत्र व्याख्याता कथयति तच्चाग्रे तदार्धधातुकनिरूपणे स्पष्टी भविष्यति। अग्रे अग्रे तदार्धधातुकनिरूपणे तदार्धधातुक इति न स्यात्, तत्तद्धातुनिरूपणे इति वा स्यात्। आर्धधातुके एव कश्चन कः आमां सत्यं सत्यं, यतोहि आर्धधातुके परतः एव इडागमस्य विवादः भवति खलु, इडागमः कर्तव्यः वा न वा इति। अतः तच्च अग्रे तदार्धधातुकनिरूपणे स्पष्टी भविष्यति। नाम यत्र आर्धधातुकनिमित्तीकृत्य इडादीनि कार्याणि अग्रे यत्र यत्र वक्ष्यन्ते तत्रैव स्फुटी भविष्यन्ति। नाम कुतः गणान्तरीयाः धातवः तत्र न स्वीकृताः। सम्यक्। अतः तत्र झटिति वयम् अवगमिष्यामः, ओह् अयं तु स्विद् धातुः दैवादिकः नास्ति, अतः एषः अनुदात्तः नास्ति, एषः उदात्तः एव वर्तते, अतः इतः परतः विद्यमानस्य आर्धधातुकस्य इडागमः भवतु। परन्तु यदि दिवादिगणे स्मः तत्र स्विद् धातुः वर्तते, आम् अत्र तु शनानिर्देशः कारिकासु अस्माभिः पठिताः, अतः अस्य तत्र परिगणनं कृतं वर्तते, अतः अयं धातुः अनुदात्तः वर्तते। अनुदात्तः यदि वर्तते तर्हि एकाचोपदेशेनुदात्तात् इति निषेधः तत्र प्रवर्त्स्यति एव। अतः आर्धधातुकस्य वलादेरार्धधातुकस्य इडागमः च तत्र न भवति, न भविष्यति इति निर्णयः तत्र अस्माभिः अग्रे करिष्यते। अतः तच्च अनुपदमेव अग्रे स्पष्टी भविष्यति, यदा वयम् उदाहरणमुखेन अग्रे अस्याः व्यवस्थायाः सम्मुखीकरणं करिष्यामः। अतः इमाः कारिकाः यदि कण्ठस्थीकृताः स्युः, नूनमेव अग्रे अस्माकं तिङन्तप्रकरणम् इतोपि सरलतया अग्रे धाविष्यति। अस्तु, नाम अवगमनपथे सरलतया धाविष्यति। नवमश्लोकस्य उत्तरार्धं पुरस्कृत्य कथयति, इङ्गितं करोति व्याख्याता अमी तथेति। मूले पश्यन्तु, निजिर् विजिर् शक्ल् इति सानुबन्धाः अमी तथा इति। निजिर् नाम इर् इति अनुबन्धेन सहितः पठितः, विजिर् अयमपि इर् इति अनुबन्धेन सहितः पठितः, शक्ल् इति ल् इति अनुबन्धेन सह पठितम् एतद्धातुत्रयम्। कथयति उक्तानुबन्धरहितानां व्यावृत्तये इत्यर्थः। अमी तथा नाम एवमपि तथा, एवमपि तद्वदेव नाम निजिर् विजिर् शक्ल् एवं रीत्या अनुबन्धसहितः निजिर् धातुः यस्मिन् गणे पठितः वर्तते तद्गणीयस्यैव ग्रहणं भविष्यति। विजिर् यस्मिन् ग्रहणे पठितः वर्तते तद्गणीयस्यैव ग्रहणं भविष्यति। शक्ल् यस्मिन् ग्रहणे पठितः तद्गणीयस्यैव शकधातोः ग्रहणं भविष्यति। यत्र निजिर् इति अनुबन्धेन सह न पठितः वर्तते, निज् एवं रीत्या पठितः वर्तते। विजिर् इति अनुबन्धेन इर् इति अनुबन्धेन सहितः न पठितः वर्तते, विज इति पठितः वर्तते। शक्ल् इति लृ इति अनुबन्धेन सह न पठितः वर्तते, शक् इत्येवं रूपेण एव पठितः वर्तते, तर्हि तस्य ग्रहणं तु न भविष्यति इति भावः। सम्यक्। किन्निमित्तं ग्रहणं न भविष्यति, अनुदात्तत्वेन ग्रहणं न भविष्यति इति भावः। समीचीनम्। अग्रे कथयति, एतदपि तत्तदार्धधातुके। पूर्वं किमुक्तं, तत्तदार्ध नाम पूर्वमुक्तवान् खलु, तच्च तदार्धधातुके, तत्र तद् इति एकं तद् इत्यपि योजनीयम् अतिरिक्तम्। तत्तदार्धधातुके स्पष्टी भविष्यति इति यत् पूर्वमुक्तं खलु, तद् अधुना स्पष्टतया तत्र टङ्कणदोषः अस्ति तावदेव। अस्तु, एतदपि
तत्तदार्धधातुकनिरूपणे स्पष्टी भविष्यति। नाम धातुसम्बद्धः सः आर्धधातुकलकारः अथवा आर्धधातुकप्रत्ययः यत्र यत्र विहितः भविष्यति तत्र अस्यापि स्पष्टीकरणम् अग्रे एव भविष्यति। सद्यः अस्माभिः बुद्धौ स्थापनीयम् एते धातवः उदात्ताः एते च अनुदात्ताः भवन्ति हलन्तेषु इति। सम्यक्। दशमस्य श्लोकस्य आरम्भे इङ्गितं करोति व्याख्याता विन्दतिरिति। मूले पश्यामः विन्दतिश्चान्द्रदौर्गादेः इष्टो भाष्येऽपि दृश्यते इति। तत्र विन्दति कथयति विद्ल् लाभे इति तौदादिकः तुदादिगणे पठितः वर्तते धातुः। विन्दतिः इत्यनेन सः धातुः ग्राह्यः। कथयति मूले उक्तं चान्द्रदौर्गादेः इष्टः भाष्येऽपि दृश्यते। नाम चान्द्रदौर्गादिव्याकरणसम्मतः नाम चान्द्रव्याकरणस्य दौर्गव्याकरणस्य नाम दुर्गाचार्यः एकः जातः दुर्गाख्यः दुर्ग इत्याख्यः एवमेव चन्द्राचार्यः तैः रचितं यद् व्याकरणं तद्व्याकरणे एतद्धातुद्वयमपि अनुदात्तत्वेन अङ्गीकृतं वर्तते सम्मतं वर्तते इति भावः। कथयति भाष्येऽपि दृश्यते इति। कथयति विन्दति विनत्ति विद्यति इति तत्र पाठादिति भावः। नाम भाष्येऽपि परिगणनसमये तत्र विन्दति इति धातुः तत्रापि स्वीकृतः वर्तते। अतः सः अपि अनुदात्तत्वेन अत्र ग्राह्यः इति भावः। एनमिति विन्दतीम् इत्यर्थः। अग्रिम नाम एकादशस्य नैव दशमस्य उत्तरार्धं पठनीयं श्लोकस्य। कथयति व्याघ्रभूत्यादयस्त्वेनं नेहपेठुरिति स्थितं। व्याघ्राचार्यः भूत्याचार्यश्च नेहपेठुः नाम नेह नाम उदात्तसङ्कलने एतं धातुं न पठितवन्तः इति भावः। कथयति नेहपेठुरिति नाम अत्र नाम अनुदात्तेषु ते विन्दधातोः सङ्कलनं न कृतवन्तः व्याघ्रभूत्यादयः केचन आचार्याः इति भावः। कथयति तथापि भाष्यप्रामाण्यात् अस्य अनिट्कत्वम् इति भावः। नाम भाष्यप्रामाण्यात् अयं धातुः अनुदात्तः ग्राह्यः अपि च अस्य अनिट्कत्वं भवति। नाम एकाच उपदेशे अनुदात्तात् इति शास्त्रबलात् प्रकृते आर्धधातुकस्य इडागमः न भवति इति भावः। सम्यक्। अग्रे कथयति रञ्जिमस्जि इत्येकं पदं मूले रञ्जिमस्जि नाम एकादशी अन्तिमा च कारिका अथवा एकादशः अन्तिमः श्लोकः अयं रञ्जिमस्जि इति एकं पदं वर्तते। रञ्जधातुः मस्जधातुः च तत्र विवक्षितः। अधिपदी इति द्वितीयं पदं वर्तते। तद्विषये व्याख्यात्रा अधुना नोक्तं परन्तु अस्माभिः द्रष्टव्यम्। अधिपदी नाम अदधातुः पदधातुः। अग्रे नुदक्षुध शुषिपुषि शिशिः। कथयति व्याख्याता नुद् क्षुध् इति पृथक् कृते पदे नुद् इति पृथक् पदं वर्तते क्षुध् इति च पृथक् पदं वर्तते। क्वचित् नुद् इत्यस्य तुद् इत्यपि पाठः दृश्यते इत्यपि कथयति सम्पादकः। अस्तु। कथयति शुषिपुषि इत्येकं पदं नाम शुषिपुषि इति भिन्नं पदं शिशिरित्यनन्तरं नाम शिशिः इति अन्यत् पदं वर्तते। इत्येते इति शेषः नाम एते धातवः सन्ति रञ्ज मस्ज अद् पद् नुद् क्षुध् शुष् पुष् शिष्। कथयति नवेहेति मूले पश्यन्तु भाष्यानुक्ताः नवेहोक्ताः व्याघ्रभूत्यादिसम्मतेः इति। नव नाम नवधातवः भाष्यानुक्ताः अपि नाम भाष्ये अनुक्ताः अपि इह अनुदात्तेषु परिगणिताः इत्यर्थः। अनुदात्तेषु परिगणिताः वर्तन्ते पूर्वं भट्टोजिदीक्षितेन इति भावः। कुतः कथयति कुत इत्यतः व्याघ्रभूत्यादिसम्मतेरित्यर्थः। भाष्ये तु एभ्यः नवभ्यः अन्येषां परिगणनं नवानाम् अपि येषाम् उपलक्षणम् इति भावः। आदौ मूलस्य श्लोकस्य सामान्येन अर्थं पश्यामः तदनन्तरं व्याख्यायाम् अवतरामः।
कथित भाष्यानुक्ताः नवेहोक्ताः व्याघ्रभूत्या सम्मतेः नाम भाष्ये यद्यपि एते नव धातवः न परिगणिताः वर्तन्ते इह उक्ताः नाम येषां हलन्तानां धातूनाम् अनुदात्तत्वेन परिगणने भट्टोजिदीक्षितेन उक्ताः व्याघ्रभूत्यादि सम्मतेः नाम भाष्ये नोक्ताः तथापि व्याघ्रभूत्यादि आचार्याणां सम्मतेन एतेषामपि अत्र परिगणनं कृतं वर्तते इति भावः। व्याघ्रभूतिः इति एकः एव कश्चन आचार्यः, व्याघ्रः भिन्नः भूतिः भिन्ना इति न, व्याघ्रभूत्यादयः केचन आचार्याः तेषां मतं पुरस्कृत्य ते अनुदात्तत्वेन एतान् न पठन्ति, परन्तु भाष्ये तु परिगणनं कृतं वर्तते, अतः ते अपि अत्र उक्ताः अथवा परिगणिताः आसु कारिकासु इति भावः। सम्यक्। अधुना व्याख्यानं प्रति आगच्छामः। कथयति भाष्ये तु एभ्यः नवभ्यः अन्येषां परिगणनं नाम एते ये नव वर्तन्ते व्याघ्रभूत्यादिभिः ये परिगणिताः वर्तन्ते, नवभ्यः अन्येषां परिगणनं नवानाम् अपि येषाम् उपलक्षणम् इति भावः। नाम भाष्ये एते नव न परिगणिताः, एतेभ्यः भिन्नाः अन्ये परिगणिताः, अन्येषां यत् परिगणनं कृतं तत् परिगणनं नवानामपि येषां नाम व्याघ्रभूत्यादिभिः ये नव परिगणिताः वर्तन्ते तेषाम् उपलक्षणं, तेषामपि तत्र ग्रहणं भवति, तेषामपि स्वीकरणं भवति इति भावः। कुतः तत्र प्रामाण्यं दीयते अग्रे किम् तेन रक्तं रागात् रजधातुः पठितः वर्तते, पश्यन्तु रञ्जधातुः, तस्मात् क्तप्रत्ययः वर्तते, इड् दृश्यते वा मध्ये न दृश्यते, अतः अयमपि अनिड् वर्तते, अतः व्याघ्रभूत्यादिभिः तस्य सङ्कलनं सम्यक् एव कृतं वर्तते। तदस्मिन्नन्नं प्रायेण संज्ञायां तदस्मिन् अन्नम् इत्यत्र अद् शब्दात् क्तप्रत्ययः परतः वर्तते, अद् क्त दकारस्यापि नकारः भवति, तकारस्यापि नकारः भवति, मध्ये इट् दृश्यते वा, अन्यथा अदितम् इति भवति स्म, परन्तु न दृश्यते, परन्तु सूत्रकारेण तथा अनिट्त्वेन प्रयोगः कृतः वर्तते, अतः व्याघ्रभूत्यादिभिः अत्र सङ्कलनं यदि कृतं वर्तते तद्युक्तमेव अस्ति। अग्रे क्तो कृतमितप्रतिपन्नाः पन्नाः, पश्यन्तु प्रतिपन्नाः इत्यत्र पदधातुः पठितः वर्तते, अत्रापि पदधातोः क्तान्तं रूपं भवति इदं किं प्रतिपन्न इति, तर्हि अत्र इड् दृश्यते न दृश्यते खलु, अतः अस्यापि व्याघ्रभूत्यादिभिः यदि सङ्कलनं कृतं वर्तते तद् युज्यते एव, क्लेशो नास्ति, भाष्यपरिगणनं न कृतं स्यात् चेदपि। कथयति शुष्कधृष्टौ शुषिधातुः अस्ति अत्र, पश्यन्तु इडागमः अस्ति वा, अपि च आम् सूत्रे अत्र इडागमः अस्ति वा, नास्ति, अतः अयमपि अनिड् वर्तते, अतः अनिट्त्वेन अस्यापि अत्र सङ्कलनं कृतं सम्यक्। कथयति क्तेन नै विशिष्टेन नै विशिष्टः शिष्ट इति शब्दः आगतः, तत्र शिषधातोः अपि परिगणनं कृतम् अभूत्, अत्र शिषधातोः क्तप्रत्यये सति शिष्ट इति प्रयोगः यः सिद्धः तत्र इडागमः अस्ति वा, नास्ति खलु। कथयति इत्यादि सौत्रप्रयोगाः नाम सूत्रकारेण कृताः प्रयोगाः, अपि च नुन्नः नुद् धातुः वर्तते, मग्नः मस्ज धातुः वर्तते, पुष्टः पुषधातुः वर्तते, मङ्क्ता मस्ज धातुः वर्तते, मङ्क्तव्यम् इत्यत्रापि मस्ज धातुः वर्तते। कथयति इत्यादि भाष्यप्रयोगाश्च अत्र लिङ्गम्, भाष्ये तत्र एवं रीत्या एते नुदादयः रञ्जमश्च अधिपदि अथवा नुद् क्षुद् इत्यादयः धातवः दृश्यन्ते, तत्र च इडागमः न दृश्यते, अतः यद्यपि पृथक्तया परिगणनं न कृतं स्यात्, परन्तु भाष्यस्य व्यवहारेण ज्ञायते यत् एते अपि नवधातवः अनुदात्ताः स्युः, अत एव अत्र एका च उपदेशेनुदात्तात् इत्यनेन इडागमः न भवति इति भावः। अतः व्याघ्रभूत्यादिराचार्यैः एतेषां नवानामपि सङ्कलनम् अनुदात्तेषु यत् कृतं तद् युज्यते एव, दोषः नास्ति, अतः एव तत्र सूत्रभाष्यप्रयोगान् पुरस्कृत्य दृष्ट्वा च व्याघ्रभूत्यादीनामपि मतं पुरस्कृत्य तेषां नवानामपि सङ्कलनमत्र द्व्योत्तरशते धातुषु कृतवान् भट्टोजिदीक्षितमहोदयः सङ्कलनम् इति भावः। सम्यक्। कथयति इत्यनिट्कारिकाः नाम इमाः कारिकाः अनिट्कारिकाः इति नाम्ना अपि प्रसिद्धाः वर्तन्ते, नाम
अनुदात्ताः सम्पाद्यन्ते इमाः कुतः एका च उपदेशेऽनुदात्तात् इत्यनेन तत्र परतः बलादेः आर्धधातुकस्य इडागमः यथा न स्यात् तदर्थं सम्यक्। इतः अग्रे वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुवादिप्रकरणस्यास्य अस्माकं क्रमे 48 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।